दुग्धाब्धेन्दु हराद्रिकुन्दवपुषम् रक्ताम्बुजाक्षं हरिं राकापूर्ण शशाङ्कबिम्बविलसच्छुप्राब्ज पीठस्थितम् हेषावेदघनध्वनध्वनितखं बालार्करक्ताम्बरम् मुद्रा पुस्तकशङ्खचक्रविलसद्बाहुं भजे श्वाननम् प्रणम्य शिरसा देवं नारायणमशेषगम् रमावक्षोजकस्तूरे पङ्कमुद्रितवक्षसम् सर्वशास्त्रार्थतत्त्वज्ञः पाराशर्यस्तपोधनः हिताय सर्वजगतां नारदं मुनिमब्रवीत् नादविद्या विशेषज्ञं कर्पूरधवलाकृतिं महती नादसन्तुष्टमानसं महितं परम् हिरण्यगर्भसम्भूतं हिरण्याक्षारिसेवितं पुण्यराशिं पुराणज्ञं पावनीकृतदिक्तटम्। व्यास उवाच देवर्षे नारद श्रीमन् साक्षात् ब्रह्माङ्गसम्भवा भवानशेष विज्ञानपारगस्तपसां वेदान्तपारगः सर्वशास्त्रार्थ प्रतिभोज्वलः परब्रह्मणि निष्णातः सच्चिदानन्दविग्रहः जगद्धिताय जनितः साक्षादिव चतुर्मुखः हन्यन्ते भवता दैत्याः दैत्यारिभुजविक्रमैः लोकानुग्रहकर्ता त्वं त्रैलोक्यं तद्वदानघा मनुष्या ऋषयो देवाः त्वय्येव मुनिसत्तमा कर्ता त्वं लोककायानां परत्र परिनिष्ठितः पृच्छामि त्वामशेषज्ञं निदानं सर्वसम्पदाम् सर्वसंसारनिर्मुक्तम् आपद्घ्नं शान्तमानसम् यत्सर्वलोकहितकृत् यत्प्रशंसन्ति योगिनः यतश्चराचरं विश्वं धृतं येन महामुने स्पृहयन्त्युन्नतप्राप्तिं यस्मिन् ब्रह्मादिदेवताः निर्वाणवनसंहार यतो विश्वस्य सत्तमा यस्य प्रभावात् ब्रह्माद्याः लभन्ते वाञ्छितं फलम् दारिद्र्यनाशो जायेत यस्मिन् श्रुतिपथं गते विवक्षितार्थनिर्वाहमुखान् निस्सरते जगेः नृपाणां राज्यहीनानां येन राज्यं भविष्यति अपुत्रः पुत्रवान् येन वन्ध्या पुत्रवती भवेत् शत्रूणामचिरान्नाशो ज्ञानं ज्ञानेप्सुनामपि
चातुर्वर्गफलं यस्या जपाद्भवति सुव्रता भूतप्रेतपिशाचाद्याः यक्षराक्षसपन्नगाः ज्वरादिवातरोगाश्च यस्य स्मरणमात्रतः मुच्यन्ते मुनिशार्दूला यद्वाखिलजगत्थितं तदेतदिति निश्चित्य ब्रूहि मे सकलं गुरो। इत्युक्तस्तेन मुनिना व्यासेनामिततेजसा बद्ध्वाञ्जलिपुटो भूत्वा सादरं वैणिको मुनिः नमस्कृत्य जगन्मूलं लक्ष्मीकान्तं परात्परं नमो वाक्यं पुरश्चक्रे मन्त्रेणानेन विष्णवे। ओंकारोद्गीतरूपाय ऋग्यजुस्साममूर्तये नमो हयोत्तमाङ्गाय वाञ्छितार्थं प्रयच्छ मे। अज्ञानतिमिरं छिन्दि ज्ञानमाशु प्रयच्छ मे। देहि मे सम्पदं देवा हयशीर्ष नमोऽस्तु ते। भूतप्रेतपिशाचादीन् छिन्दि देव जनार्दना ज्वरादीन् सकलान् रोगान् नाशयाशु रमापते। दारिद्र्यं सकलं छिन्दि कुरु सौभाग्यभाजनं शत्रून्नाशय देवेश हयशीर्ष नमोऽस्तु ते। मेधां विद्यां बलं प्रज्ञां सम्पदौ पुत्रपौत्रकान् देहि मे सकलं देवा हयशीर्ष नमोऽस्तु ते। कर्कोटकमुखान् सर्पान् सविषान् विलयं नया अमृतं कुरु मां देवा हयशीर्ष नमोऽस्तु ते। स्त्रीवश्यं जनवश्यं च राजवश्यं परात्परं कुरु देवाङ्गना बृन्दसेव्यमान पदाम्बुजा। हंसाय परमेशाय चन्द्रमण्डलवासिने नमो हयोत्तमाङ्गाय वाञ्छितार्थं प्रयच्छ मे। ऋग्यजुस्सामरूपाय ऋताय महसे नमः। ऋक्षेशबिम्बमध्यस्थ राजीवासनवाजिने वेदान्तवेद्याय वेदाहरणकर्मणे वादाहव महाबाहो भ्रंशिने ब्रह्मणे नमः। प्रज्ञाप्रदायिने नित्यं भजतां भावितात्मना प्रणवोद्गीतवपुषे प्रणतिं प्रतिपादये। मन्दारकुन्दस्फटिक महनीयोरुवक्षसे मनीषाप्रददेवाय महाश्वशिरसे नमः। इति 12 मन्त्रेण नमस्कृत्य जनार्दनं प्राह प्रसन्नवदनः पाराशर्यमनिन्दितम्। साधु साधु त्वया पृष्टः मुने सत्यवती सुता कृष्णाध्वरात् समुद्धृत्य विलोक्य निखिलागमान्
संशोध्य सर्वशास्त्राणि समालोक्येतिहासकान् पुराणमन्त्रशास्त्राणि मथित्वा दर्शनान्यपि सर्वतः सारमुद्धृत्य तव वक्ष्ये यथार्थतः अवधाने मनः कृत्वा श्रुत्वा शृणु सत्यवती सुता अशेषलोकहितकृतज्ञानतिमिरापहम् अणिमादिगुणोपेतं हयग्रीवस्य पञ्जरम् अर्च्यं ब्रह्मादिभिर्देवैरनन्ताद्वैतकारणम् उपास्यमानं सततम् उमाजानिमुखैः सुरैः ब्रह्महत्यादिपापघ्नम् अपूर्वफलदायकम् सारस्वतादिसंसृष्टकारणो कवितावहम् सङ्गीतविद्यानिलयं श्रुतिदं पुत्रदायकं किमुच्यते महाभागा प्रभावस्तस्य शाश्वतः यस्य प्रभावात् ब्रह्मापि ब्रह्मत्वमगमत् पुरा शम्भुः शम्भुत्वमापन्नः शक्रः शक्रत्वमागतः जप्त्वा यक्षेशतां प्राप्तः कुबेरः पञ्जरोत्तमं जप्त्वा बृहस्पतिः सम्यक् हयग्रीवस्य पञ्जरम् हयग्रीवप्रसादेन वाचस्पत्यमवाप्तवान् प्राचीदिक्पालतां यातः श्रुत्वेदं पञ्जरं पुरा अस्मादन्येऽपि दिक्पाला तत्तत्स्थानं गताः ध्रुवम् लब्ध्वोपदेशं गिरिराट् सैनापत्यं गतो गुहः सर्वक्षत्रवधं चक्रे रामश्चास्य जपान्मुने राजा बभूव सर्वेषां शशाङ्कोऽस्य प्रभावतः सूर्यस्तेजस्वितां प्राप्तः लब्ध्वेदं ब्रह्मणोऽन्तिकात् शुक्रस्य कविता सिद्ध्यौ प्रायच्छच्चन्द्रशेखरः प्रह्लादोऽस्य जपादेव तीर्त्वा बाधामहां बुधिं भक्त्या परमया युक्तः कैवल्यं परमं ययौ धर्मराज इति ख्यातिं यमोऽपि गतवान् ध्रुवम् रामो ददाति सर्वेभ्यो जपात् सकलसम्पदः एतत् पञ्जरमाहात्म्यम् असुभूयोर्वशीचिरं ख्यातिं जगामदेवेषु बुधपुत्रपुरूरवाः लब्ध्वेदं पञ्जरप्राप्तिं मुक्तिं सन्मानतो जपात् धर्मार्थकाममोक्षाणाम् इदमेव परायणम् पुरा सर्वासु विद्यासु नष्टासु प्रलये मुने नारायणो जगत्कर्ता रमाश्रितभुजान्तरः निस्वाध्याय वषट्कारस्वथा स्वाहा विवर्जितं विलोक्य भुवनं कृत्स्नं किमिति व्याकुलो भवत् अन्वीक्ष्य वेदशास्त्राणि नापश्यत् किमपि प्रभुः हयग्रीवतनु प्राप्य सच्चिन्मुखमयीं ततः
निष्कळङ्कस्य शिक्षायां निर्निद्रकमलेक्षणा नित्यामचिन्त्य विभवां नीराजितपदां सुरैः चन्द्रमण्डलमध्यस्था पुण्डरीकनिषेदुषीं शङ्खचक्राक्षवलया पुस्तकोज्ज्वलबाहुका पूरयित्रीं जगत्सृष्णं प्रभया देहजातया ऋषिभिः प्राक्तनैर्ध्येयां ज्ञानविज्ञानपूरिताम् मनोवाग्विषयातीतामागमान्तनिवासिनीं शोकात्तीर्त्वा गुणोन्मुक्ताम् अवस्थात्रयवर्जिताम् सम्यग्वीरासनासीनः साक्षाच्चिन्मात्रविग्रहः अध्यासीत् पञ्जरं स्वीयं वेदसारमचिन्तयन् अष्टवारमिदं ब्रह्मन्नष्टाविंशति संख्यया आवर्तयन् ददर्शाग्रे प्रणवो पञ्जरोद्भवम् गायत्री प्रणवाज्ञज्ञे ततः साङ्गादयो मुखाः स्मृतयश्च पुराणानि सेतिहासानि सत्तमा तस्मादशेषविद्यानां निदानमिदमिष्यते उपादिशद्गिरीशाय हयग्रीवस्य पञ्जरम् अस्मादवाप्तवानेतद्ब्रह्मालोकपितामहः ब्रह्ममुनीनां सर्वेषां गुह्यं चोपदिशत् स्वयम् अहमिन्द्रादिदेवानां तत्तत्स्थानं प्रसिद्धये उपदेशं तवाप्यद्य दास्यामि नियतं व्रता त्वया सर्वेषु लोकेषु ख्यातिमेतद्गमिष्यति शठाय गुरुभक्ताय चलायानात्मवेदिने कृतघ्नायाभिशप्ताय कुलघ्नाय कृतात्मने कथञ्चिदपि नो दध्यात् हयग्रीवस्य पञ्जरम् अस्य स्मरणमात्रेण सर्वं सिद्ध्यति भूतले श्रीवाक्कामी विशेषेण धारयेत् पञ्जरोत्तमम् एकैकमन्त्रं प्रत्येकं पठ्यं मत्रोऽपि इष्यते तस्मात् सर्वप्रयत्नेन धार्यमेतच्छुभेप्सुभिः ऋषिरस्य हयग्रीवो देवता तु स एव हि प्रोक्तमानुष्टभं छन्दः सर्वैर्देवैर्नियुज्यते क्षीराम्भोनिधिसङ्काशं कमलायतलोचनं कलानिधिकृतावासं कर्णिकापीठवासिनं ज्ञानमुद्राक्षवलया शङ्खचक्रलसत्करं भूषाकिरणसन्दोहनीराजितदिगन्तरं वक्त्राब्जनिर्गतोद्दामा वाणी सन्तानशोभितं देवता सार्वभौमं तं ध्यायेदिष्टार्थसिद्धये हयग्रीवशिरः पातु ललाटं चन्द्रमध्यगः शास्त्रदृष्टिर्दृशौ पातु मुखं ब्रह्मात्मकश्रुतिः घ्राणं गन्धात्मकः पातु वदनं यज्ञसम्भवः जिह्वां वागीश्वरः पातु
मुकुन्दो दन्तसंहितम् ओष्ठं ब्रह्मात्मकं पातु पातु नारायणोधरम् शिवात्मा चिबुकं पातु कपोलौ कमला प्रभुः बिम्बात्मा पिठरौ पातु कर्णौ नादात्मको मम भुजौ चतुर्भुजः पातु करौ दैत्येन्द्रमर्दनः ज्ञानात्मा हृदयौ पातु विश्वात्मा कुजयुग्मकम् मध्यमं पातु सर्वात्मा पातु पीताम्बरः कटिम् कुक्षिं रक्षतु विश्वात्मा बलिभङ्गो वलित्रयम् नाभिं मे पद्मनाभो व्यात् गुह्यं गुह्याथ बोधकः ऊरु दामोदरः पातु जानुनी मधुसूदनः पादौ त्रिविक्रमः पातु पातु पादाङ्गुलीर्हरिः सर्वाङ्गौ सर्वगः पातु पातु रोमाणि केशवः धातूनादिहितः पातु भार्यां लक्ष्मीपतिर्मम पुत्रान् विश्वकुटुम्बी मे पातु बन्धून् सुरेश्वरः वित्तमिन्द्रात्मकः पातु वह्न्यात्मा शत्रुसंहतेः प्राणान् वायव्यात्मकः पातु क्षेत्रं विश्वम्भरात्मकः वरुणात्मा रसान् पातु व्योमात्मा हृद्गुहान्तरम्